व्यक्त अव्यक्तम् इदं व्यक्ताव्यक्तम् इदं न किञ्चित् अभवत् किञ्चिदभवत् प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वयि आगतायां लयम् व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् नो मृत्युः च मृत्युश्च तदा अमृतं च समभूत् न अहनः न रात्रेः स्थितिः तत्र एकः त्वम् अशिष्यदाः किल परानन्दप्रकाशात्मना नो मृत्युश्च तदामृतं च समभून्नानो न रात्रे स्थितिः तत्रैकस्त्वमशेष्यदा किल परानन्दप्रकाशात्मना व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् नो मृत्युश्च तदामृतं च समभून्नानो न रात्रे स्थितिः तत्रैकस्त्वमशेष्यदा किल परानन्दप्रकाशात्मना कालः कर्म गुणाः च जीवनिवः चिल्लीलारदिं येयुषि तु अयि त्वयि तदा निर्लीनताम् आययुः निर्लीनतामाययु कालकर्मगुणाश्च जीवनिवः विश्वं च कार्यं विभो चिल्लीलारदिमेयुषि त्वयि तदा निर्लीनतामाययु तेषां न एव वदन्ति असत्त्वम् अयि वदन्त्यसत्त्वमयि भोः शक्ति आत्मना तिष्ठतां नो चेद किं गगनप्रसूनसदृशां भूयः भवेद् सम्भवः तेषां नैव वदन्त्यसत्त्वमयि भो शक्त्यात्मना तिष्ठता नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः कालकर्मगुणाश्च जीवनिवः विश्वं च कार्यं विभो चिल्लीलारदिमेयुषि त्वयि तदा निर्लीनतामाययु तेषां नैव वदन्त्यसत्त्वमयि भो शक्त्यात्मना तिष्ठता नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपरार्धकालविगतौ ईच्छां द्विपरार्धकालविगतावीच्छां सिसृच्छात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी
भावाय माया स्वयम् एवं च द्विभरार्धकालविगदा वीचांसि सृच्छात्मिका बिभ्राणे त्वयि चोक्षुभे त्रिभुवने भावाय माया स्वयम् मायादः गलु कालशक्तिः अखिलादृष्टं कालशक्तिरखिलादृष्टं स्वभावः अपि च स्वभावोऽपि च प्रादुर्भूय गुणान् विगास्य विदधुः तस्याः सहायक्रियाम् मायादागलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विगास्य विदधु तस्या सहायक्रियाम् एवं च द्विभरार्धकालविगदा वीचांसि सृच्छात्मिका बिभ्राणे त्वयि चोक्षुभे त्रिभुवने भावाय माया स्वयम् मायादागलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विगास्य विदधु तस्या सहायक्रियाम् माया सन्निहितः अप्रविष्टवपुषा साक्षी इति गीतः भवान् वेदैः तां प्रतिबिम्बतः विविशिवान् जीवः अपि न एव अपरः माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् वेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादि प्रतिबोधिताः अद भवदा संजोदिता च स्वयं माया सा गलु बुद्धितत्त्वम् असृजत् यः असौ महान् उच्यते कालादिप्रतिबोधिताद भवता संजोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् वेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताद भवदा संजोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्र असौ त्रिगुणात्मकः अपि च महान् सत्त्वप्रधानः स्वयं जीवे अस्मिन् खलु निर्विकल्पम् अहम् इति उद्बोधनिष्पादकः तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधान स्वयं जीवे
खलु निर्विकल्पमहमित्युद्बोधनिष्पादक चक्रे अस्मिन् सविकल्पबोधकम् अहं तत्त्वं महान् गल्वसौ सम्पुष्टं त्रिगुणैः तमोदिबहुलं विष्णो भवत्प्रेरणात् चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वं महान् गल्वसौ सम्पुष्टं त्रिगुणैस्तमोदिबहुलं विष्णो भवत्प्रेरणात् तत्रासौ त्रिगुणात्मको बीजमहान् सत्त्वप्रधान स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादक चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वं महान् गल्वसौ सम्पुष्टं त्रिगुणैस्तमोधिबहुलं विष्णो भवत्प्रेरणात् सः अहं च त्रिगुणक्रमाद् त्रिविधताम् आसाद्य वैकारिकः भूयः तैजस तामसौ इति भवन् आद्येन सत्त्व आत्मना सोऽहं च त्रिगुणक्रमात् त्रिविधतामासाद्य वैकारिको भूयस्तैजसतामसा विधि भवन्नाद्येन सत्त्वात्मना देवान् इन्द्रियमानिनः अकृत दिशाः वाद अर्क पाशि अश्विनः वन्नि इन्द्र अच्युत मित्रगान् विदु विधि श्रीरुद्र शारीरगान् देवानिन्द्रियमानिनो अकृत दिशावादार्कपाश्यश्विनो वन्नीन्द्राच्युतमित्रगान् विधुविधि श्रीरुद्रशारीरगान् सोऽहं च त्रिगुणक्रमात् त्रिविधतामासाद्य वैकारिको भूयस्तैजसतामसा विधि भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो अकृत दिशावादार्कपाश्यश्विनो वन्नीन्द्राच्युतमित्रगान् विधुविधि श्रीरुद्रशारीरगान् भूमन् मानस बुद्धि अहङ्कृति मिळ चित्त आख्य वृत्ति अन्वितम् भूमन्मानस बुद्ध्यहङ्कृति मिळ चित्ताख्य वृत्त्यन्वितम् तद् च अन्तःकरणं विभो तव बलाद् सत्त्वांश एव असृजत् तच्चान्तःकरणं विभो तव बलाद् सत्त्वांश एवासृजत् जातः तैजसतः दश इन्द्रियगणः तद् तामस अंशाद् पुनः तन्मात्रं नभसः मरुत्पुरपदे शब्दः अजनि तुद् बलाद् जातस्तैजसदो दशेन्द्रियगणस्तत्तामसांशात् पुनः
तन्मात्रं नभसो मरुत्पुरपदे शब्दो जनितोद्बलाद् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्विदं तच्चान्दकरणं विभो तव बलाद् सत्त्वांश एवासृजत् जातस्तैजसदो दशेन्द्रियगण तत्तामसांशात् पुनस्तन्मात्रं नभसो मरुत्पुरपदे शब्दो जनितोद्बलाद् शब्दाद् व्योम शब्दाद्योम ततः ससर्जित विभो स्पर्शं ततः मारुदम् तस्माद् रूपम् अतः महः अद च रसं तोयं च गन्तं महीम् शब्दाद्योम ततः ससर्जित विभो स्पर्शं ततो मारुदम् तस्माद्रूपमदो महोदजरसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनाद् आद्याद् धर्म अन्वितम् आद्याद् धर्मान्वितम् भूतग्राममिमं त्वमेव भगवन् प्रागाशयः प्रागाशयस्तामसाद् एवं माधव पूर्वकलनादाद्याद्यधर्मान्वितम् भूतग्राममिमं त्वमेव भगवन् प्रागाशयस्तामसाद् शब्दाद्योम ततः ससर्जित विभो स्पर्शं ततो मारुदम् तस्माद्रूपमदो महोदजरसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनादाद्याद्यधर्मान्वितम् भूतग्राममिमं त्वमेव भगवन् प्रागाशयस्तामसाद् एते भूतगणाः तदा इन्द्रियगणाः देवाः च जाताः पृथक् नो शेकुः भुवनाण्डनिर्मितिविधौ देवैः अमीभिः तदा एते भूतगणास्तदेन्द्रियगणा देवाश्च जाता पृथक् नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा त्वं नानाविध सूक्तिभिः नुदगुणः तत्त्वानि अमूनि आविशन् चेष्टाशक्तिम् उदीर्य तानि घटयन् हैरण्यम् अण्टं व्यदाः त्वं नानाविधसूक्तिभिर्नुदगुणस्तत्त्वान्यमून्याविशं चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यदा
एते भूतगणास्तदेन्द्रियगणा देवाश्च जादा पृथङ् नोषेकोर्भुवनाण्डनिर्मितिविदौ देवैरमीभिस्तदा त्वं नानाविधसूक्तिभिर्नुदगुणस्तत्त्वान्यमून्या विशन् चेष्टाशक्तिमुदीर्यता निगडयन् हैरण्यमण्डं यदा अण्टं तद् गलु पूर्वसृष्टिसलिले तिष्ठद् सहस्रं समाः निर्बिन्दन् अघृताः चतुर्दश जगद् रूपं विराडाह्वयम् अण्टं तद्गलु पूर्वसृष्टसलिले तिष्ठत् सहस्रं समा निर्बिन्दन्नघृताश्चतुर्दश जगद्रूपं विराडाह्वयम् साहस्रैः करपादमूर्धनिवहैः निःशेष जीवात्मकः निर्बाधः असि मरुत्पुर आदिप सह मां त्रायस्व सर्वामयात् साहस्रैकरपादमूर्धनिवहैर्निःशेषजीवात्मको निर्बाधोऽसि मरुत्पुरादिपसमं त्रायस्व सर्वामयात् अण्टं तद्गलु पूर्वसृष्टसलिले तिष्ठत् सहस्रं समा निर्बिन्दन्नघृताश्चतुर्दश जगद्रूपं विराडाह्वयम् साहस्रै करपादमूर्धनिवहैर्निःशेषजीवात्मको निर्बाधोऽसि मरुत्पुरादिपसमं त्रायस्व सर्वामयात्